हरि ओम। सानंदमानंदवने वसंतम आनंदकंदम हतपापवृंदम वाराणसीनाथ मनाथ नाथम श्रीविश्वनाथम शरणं प्रपद्ये। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। परम सौभाग्यात् भगवत्याः जगदम्बायाः महत्या अनुकंपया अद्यहं पुनः पंचमी कारक प्रकरणम् अध्यापयितुं भवतां समेषां पुरतः समुपस्थितोऽस्मि। प्रसंगे अस्मिन् भवतां समेषां श्रोतॄणाम् अस्य गणस्य संयोजकानाम् अस्य गणस्य परामर्शकानां संरक्षकानां समेषां कृते अहं हृदयेन कार्तज्ञं बिभर्मि। अथ च भूमिकामन्तरेणैव स्वकीयं विषयम् उपस्थापयामि। यथा भवन्तः सर्वे जानन्त्येव भवद्भिः सर्वैः स्मर्यते एव यद् गतदिवसे आख्यातोपयोगे इति अनुशासनपर्यन्तम् अध्यापनं जातम्। आख्यातोपयोगे इति अनुशासनपर्यन्तं व्याख्यानं जातम्। अद्य क्रमप्राप्तम् अनुशासनमस्ति जनिकर्तुः प्रकृतिः इति। अतः अद्य जनिकर्तुः प्रकृतिः इत्यनुशासनादारभ्य स्वकीयं व्याख्यानं प्रारभ्यते। तत्र जनिकर्तुः प्रकृतिः इति पदद्वयात्मकमिदं सूत्रं। जनिकर्तुः समस्तम् इत्येकं पदम्, अथ च प्रकृतिः इति द्वितीयं पदम्। तत्र जनिकर्तुः इत्यस्मिन् पदे जनेः कर्तुः जनिकर्तुः इति समासः, षष्ठी समासः। यद्यपि जनेः कर्तुः जनिकर्तुः इति यदा षष्ठी समासः क्रियते तदा त्रजिकाभ्यां कर्तरि इत्येकं सूत्रमस्ति। येन सूत्रेण षष्ठ्या समासस्य निषेधः क्रियते। अस्य सूत्रस्य अस्य अनुशासनस्य इदमेव तात्पर्यं यद् त्रिजकाभ्याम् अर्थात् अक प्रत्ययेन निष्पन्नं यत् प्रातिपदिकं त्रिच प्रत्ययेन च निष्पन्नं यत् प्रातिपदिकं तत्प्रातिपदिक सुबन्तेन सह षष्ठ्याः समासः न भवति। अतः अत्र जनिकर्तुः इत्यत्र यदा जनेः कर्तुः इति समासः क्रियते तदा कर्तुरिति पदं क्रीधातोः त्रिच प्रत्ययकृते सति निष्पद्यते। अतः त्रिच प्रत्यय निष्पन्नं प्रातिपदिकं विद्यते कर्तरिति पदं तत्प्रकृतिकसुबन्तेन सह जनीति षष्ठ्यन्तस्य जनेः इति षष्ठ्यन्तस्य पदस्य समासः न भवितव्यः। तथापि अस्मादेव ज्ञापकात् एतत् सूत्र प्रामाण्यादेव इदं ज्ञाप्यते यद् त्रजिकाभ्यां कर्तरीति यद् निषेधात्मकम् अनुशासनं विद्यते तच्च अनुशासनम् अनित्यम्। अनित्यत्वात् अत्र प्रवृत्तिर्न भविष्यति। अनित्यस्य इदं तात्पर्यं वक्तव्यम्, अनित्यस्य इदं तात्पर्यं ज्ञातव्यं यत् यत्र इष्टस्थलं विद्यते अर्थात् इष्टस्थले निषेधः भवति यदि समास निषेधः नापेक्षते चेत् तदा समासस्य निषेधः न भवति। यतोहि व्याकरणे शब्दसाधुत्वाय एव सर्वः प्रयासः कृतः वर्तते। अतः येन केनापि प्रकारेण शब्दस्य साधुत्वं स्यात् तदर्थमेव उपायः कर्तव्यः। यतः अत्र त्रजिकाभ्यां कर्तरिति अनुशासनस्य अनित्ये एव जनिकर्तुः इति पदस्य साधुत्वं भवितुमर्हति। पाणिनिना जनिकर्तुः इति समस्तं पदमुक्तम्। अतः अत्र समास अनित्यत्वात् अतः अत्र त्रजिकाभ्यां कर्तरि इत्यनुशासनम्
अनित्यमिति मत्वा अत्र समासः विधातव्यः। प्रायः एकः नियमः वर्तते यद् इकस्तिपौ धातुनिर्देशः जनि इत्यत्र जनि कर्तुः इत्यत्र यत् जनि इति यत् पदं विद्यते तस्मिन् जनि इति किम् इकस्तिपौ धातुनिर्देशः इति रीत्या इक प्रत्ययान्तः अथवा अन्यः कश्चन वा प्रत्ययः इत्यपि कश्चन विचारः। तत्र इकस्तिपौ धातुनिर्देशः इति अत्र इक प्रत्ययान्तः न स्वीकर्तव्यः। यदि इक प्रत्ययान्तः स्यात् तदा गम हन जन खन घसाम किंगित्यलोपः अनंग इत्यनेन सूत्रेण नकारस्य लोपः स्यात्। अतः जनि इति निर्देशस्यैव असंगत्यापत्तिः। अतः जनि इति निर्देश सामर्थ्यात् अत्र इकस्तिपौ धातुनिर्देशः इति सिद्धान्तमादाय इक प्रत्ययान्तः जनि शब्दः इति न स्वीकर्तव्यः। एवमेव आगन्तुकेन इकारेण धातुनिर्देशः इत्यपि न इत्यपि अयमपि सिद्धान्तः न स्वीकरणीयः। एवं सति एकम् अनुशासनमस्ति यद् इयादिभ्यः जनेर्भावः इयादिभ्यः जनेर्भावः इति विग्रहः। अतः जनेर्भावः इत्यस्मिन् विग्रहे इञ्जादिभ्यः इत्यनेन अनुशासनेन तत्र इञ प्रत्ययः कर्तव्यः। एवं सति यदा इञ प्रत्ययः क्रियते इञकारस्य च लोपः एवं सति जनि इति निर्देशः। अथ च यद्यपि जनि धातुः प्रादुर्भावे वर्तते जनि प्रादुर्भावे इति धातुपाठे प्रादुर्भावरूपार्थे पठितः जनि धातुः तथापि अत्र प्रादुर्भावपदेन जन्मनः एव ग्रहणं कर्तव्यम्। यतोहि यदि जन्मार्थकः अयं धातुः न स्यात् प्रादुर्भावार्थकः स्यात् तदा जनिवध्योश्च इत्यनेन सूत्रेण वृद्धेः निषेधः न स्यात्। अतः अत्र यद्यपि धातुपाठे जनि इति प्रादुर्भावे रूपे अर्थे प्रादुर्भावः न जन्म तथापि अत्र धातूनामनेकार्थः इति सिद्धान्तमादाय जनि इति धातुः भवतु प्रादुर्भावे किन्तु अत्र जन्मार्थकः एव विद्यते। एवं सति जनि इति शब्दस्य साधुत्वम् एवं रीत्या जनि इति शब्दस्य साधुत्वं भवति। अत्र जनि कर्तुः जनेः कर्तुः जनि कर्तुः इति मया समासः उक्तः। तो जनेः अर्थात् जन धात्वर्थ क्रियानिरूपितं यत् कर्तृत्वं तद् कर्तृत्वस्तस्य कर्तुः या प्रकृतिः तस्याः प्रकृतेरेव अपादान संज्ञा विधीयते अनेन अनुशासनेन। जनि धात्वर्थ क्रियानिरूपितं यत् कर्तृत्वं तस्य कर्तृत्वस्य या प्रकृतिः तस्य कर्तुः या प्रकृतिः तस्याः प्रकृतेः अपादान संज्ञा भवति अनेन सूत्रेण। उदाहरणमस्ति यद् ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्र प्रजायन्ते इत्यत्र प्रापूर्वक जनिधातुर्विद्यते तद्धात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते प्रजापदे तासां प्रजानां प्रकृतिर्विद्यते ब्रह्म इति। अतः ब्रह्मवाचकस्य पदस्य ब्रह्मनिति पदस्य अपादान संज्ञा अपादानत्वाच्च पंचमी इति ब्रह्मणः प्रजाः प्रजायन्ते इति वाक्यस्य साधुता भवति। अत्र अस्मिन् सूत्रे मूलभूतः विचारः वर्तते यद् प्रकृतिपदेन कस्य ग्रहणम्। यतोहि प्रकृतिः यत्र विकारित्वम् अर्थात् उपादानकारणस्य ग्रहणं भवति प्रकृतिपदेन अथवा प्रकृतिपदेन कारणसामान्यस्य ग्रहणं भवति। तत्र किमत्र वक्तव्यं किम् उपादानकारणस्यैव ग्रहणं स्यात् अथवा कारणसामान्यस्य वा ग्रहणं स्यात् प्रकृतिपदेन इति कश्चन विचारः। तत्र एकः पक्षः विद्यते यद् प्रकृतिपदेन उपादानकारणस्यैव ग्रहणं। प्रकृतिपदेन
विकारित्वस्यैव ग्रहणम, अर्थात विकारित्वम उपादान कारणम, तो उपादान कारणस्यैव ग्रहणम। अन्यद मतमस्ति, अन्यम मतमस्ति यद प्रकृतिपदेन नहि मात्र उपादान कारणस्यैव ग्रहणं भवति किन्तु कारण सामान्यस्य। तत्र एषां मते प्रकृतिपदेन उपादान कारणस्य ग्रहणं तेषां मते दण्डात् घटः जायते, पुत्रात् प्रमोदः जायते इत्यादि स्थले कथं पंचमी भविष्यति। यतोहि यदि प्रकृतिपदेन उपादान कारणमेव गृह्यते तदा पुत्रात् प्रमोदः जायते इत्यत्र जनिधात्वर्थक्रिया निरूपितं यदकर्तृत्वं विद्यते प्रमोदपदे, तयोः तत्र प्रमोदपुत्रयोः मध्ये उपादान कारणं नास्ति। एवं सति एवमेव दण्डात् घटः जायते इत्यत्र जनधात्वर्थक्रिया निरूपितं यदकर्तृत्वं घटे तस्य घटस्य उपादान कारणं नास्ति दण्डः। अतः दण्डात् घटः जायते एवंच पुत्रात् प्रमोदः जायते इत्यादि स्थले कथम अपादान संज्ञा भविष्यति इति एकः प्रश्नः। एषां मते प्रकृतिपदेन उपादानस्य ग्रहणम्। अन्यद् मतमस्ति यद् प्रकृतिपदेन कारण सामान्यस्य ग्रहणम्। तर्हि एषां मते प्रकृतिपदेन कारण सामान्यस्य ग्रहणं भवति। तेषां मते तु अत्र दण्डात् घटः जायते इत्यत्र पुत्रात् प्रमोदः जायते इत्यत्र न तु काचित् विप्रतिपत्तिः, किन्तु विचारणीयं वर्तते यद् कारण सामान्यस्य ग्रहणं भवति इत्यत्र किं विनिगमकम् इत्यत्र विनिगमकं विचारणीयं। तत्र विनिगमकम् इदमस्ति यद् ध्रुवमपायपादानम् इत्येकं सूत्रं। ध्रुवमपायपादानम् इत्यस्मात् सूत्रात् अस्मिन् सूत्रे ध्रुवपदस्य अनुवृत्तिः क्रियते, प्रकृतिपदञ्च न क्रियते। एवं सति जनिकर्तुः इत्येव सूत्रस्य स्वरूपम्। एवञ्च ध्रुवमपायपादानम् इत्यतः ध्रुवपदस्य अनुवृत्तिः। एवं सति सूत्रार्थः भविष्यति यद् जनधात्वर्थक्रिया निरूपितं यत् कर्तृत्वं तस्य कर्तुः या अवधिः, यतोहि ध्रुवपदं तत्र अवधिबोधकं विद्यते। तो यतः ध्रुवमपायपादानम् इत्यस्मिन् सूत्रे ध्रुवपदम् अवधिबोधकम्, अतः अवधिबोधकस्य ध्रुवपदस्य अनुवृत्तौ सत्याम् अस्मिन्नपि सूत्रे तस्यैव अर्थस्य वाचकः भविष्यति ध्रुवपदम्, यः अर्थः निर्धारितः पूर्वसूत्रे। एवं सति जनधात्वर्थक्रिया निरूपितं यदकर्तृत्वं तस्य कर्तुः या अवधिः तद अवधिभूतस्य कारकस्य अपादान संज्ञा भवति। एवं सूत्रार्थः संपन्ने सति ब्रह्मणः प्रजाः प्रजायन्ते इत्यादि स्थले न दोषः। यतोहि जनधात्वर्थक्रिया निरूपितं कर्तृत्वं प्रजासु विद्यते। तासां प्रजानाम् अवधिभूतं किम् अस्ति? अवधिभूतमस्ति ब्रह्मणः इति। एवं सति ब्रह्मण इत्यादि पदानां प्रातिपदिकानाम् अवधिभूतत्वात् अपादान संज्ञा भविष्यत्येव, तदर्थं प्रकृतिग्रहणं न कर्तव्यम्। तथा च अतः प्रकृतिग्रहणस्य अस्मिन् सूत्रे वैयर्थ्यापत्तिः। अपि च यश्च अवधिः भवति, या च अवधिः भवति तदपि कारणम् एव, अवधिः कारणम् एव। एवं सति प्रकृतिग्रहणाभावेपि ब्रह्मणः प्रजाः प्रजायन्ते, पुत्रात् प्रमोदः जायते। तो पुत्रात् प्रमोदः जायते इत्यत्र प्रमोदस्य अवधिरेव, प्रमोदस्य कारणम् एव पुत्रः प्रमोदस्य कारणमेव। दण्डात् घटः जायते इत्यत्र घटस्य कारणमेव दण्डः। भवतु समवायि कारणमस्ति, असमवायि कारणं वा निमित्त कारणं वा इति अन्या कथा, किन्तु दण्डस्य कारणम् एव घटः।
एवं सति सर्वत्र सर्वत्र पादान संज्ञायां संजातायां समेषां वाक्यानां साधुत्व संभवे अस्मिन् सूत्रे प्रकृति ग्रहणं न कर्तव्यं भवति। तच्च प्रकृति ग्रहणं व्यर्थं सैव व्यर्थी भूय ज्ञापयति यद अस्मिन् सूत्रे प्रकृति पदेन न हि उपादान कारणस्यैव ग्रहणं किंतु कारण सामान्यस्य ग्रहणं। अर्थात कारण सामान्यस्य अर्थात उपादान कारणस्यापि अथ च सहकारी कारणस्यापि। तत्र यदा कारण सामान्यस्य ग्रहणं भवति तदा किमपि कारणं स्यात्, कारणं किमपि स्यात्, निमित्त कारणं स्यात्, उपादान कारणं स्यात्, अथवा समवायी असमवायी वा कारणं स्यात्, सर्वस्मिन् स्थले तन्तवः पटः जायते, नहीं, तंतुभ्यः पटः जायते इत्यादि सर्वत्र स्थले अपादान संज्ञा भविष्यत्येव। सर्वत्र अपादान संज्ञा भविष्यति। सूत्रे प्रकृति ग्रहणस्य आवश्यकता नास्ति। एवं सति यदा प्रकृति ग्रहणं ज्ञापयति यद कारण सामान्यस्य ग्रहणं तत्र कारण सामान्येन अत्र प्रोक्तं यद कारणं हि द्विविधम्, एकम उपादान कारणम अपरंच सहकारी कारणम। तो सहकारी उपादान कारणातिरिक्त यावन्त्यपि कारणानि सन्ति तेषां समेषां कारणानां सहकारी कारणेन ग्रहणं भवति। तत्र भेदः कः अस्ति? उपादान कारण सहकारी कारणयोर्मध्ये कः भेदः? एवं सति विचार्यते यद कार्येण अभिन्न देशम यत्र ही कार्येण अभिन्न देशम भवति, अर्थात कार्य कारणयोः एकः एव देशः। यत्र कार्य कारणयोः एकः एव देशः एक देशावच्छेदेन कार्यं कारणं च विद्यते तत्र भवति उपादान कारणम्। एवमेव यथा उदाहरणं दत्तं, यथा घटस्य मृतपिंडः, तो घटस्य मृतपिंडः यद्देशावच्छेदेन मृतपिंडः तद्देशावच्छेदेन घटः अपि वर्तते। अतः अत्र कार्यकारणयोः एकदेशावच्छेदेन मृतपिंडात् घटः जायते इत्यत्र हि मृतपिंडात् घटः जायते इत्यत्र हि उपादान कारणं विद्यते। एवमेव सहकारी कारणं किं भवति? यत् कार्येण भिन्न देशं कार्यस्य, अर्थात कार्य कारणयोः एकदेशावच्छेदेन स्थितिर्न भवति चेत् तत्र सहकारी कारणस्य व्यवहारः। यथा दंडचक्रादि, तो दंडादि यत् कारणं तत्र घटदंडयोर्मध्ये यद्यपि दंडस्य भ्रमिद्वारा कार्यजनकत्वं वर्तते किंतु तत्र भिन्न भिन्न देशः, अतः भिन्न भिन्न देशत्वात् अत्र सहकारी कारणम्। एवं रीत्या कारण प्रकृतिपदेन कारणपदेन समेषां कारणानां ग्रहणे न कश्चन दोषः। इदानीं ये विचारयन्ति यद का प्रकृतिपदेन उपादान कारणस्यैव ग्रहणं तेषां मते पुत्रात् प्रमोदः जायते अस्य दंडात् घटः जायते, अनयोः स्थले या एतादृश स्थले कथं पंचम्याः साधुत्वम्? तत्र उक्तं केनचित् यद् दंडात् घटः जायते इत्यादि स्थले अथ च पुत्रात् प्रमोदः जायते इत्यादि स्थले च ध्रुवम् अपाये अपादानम् इत्यनेनैव सूत्रेण इत्यनेन अनुशासनेनैव अत्र पंचमी सिद्धा, कारक पंचमी सिद्धा, नास्ति आवश्यकता अस्मिन् अनुशासने प्रकृतिपदेन कारण सामान्यस्य ग्रहणं स्यात् इति आवश्यकं नास्ति। परञ्च वैयाकरण निकाये
कारणपदेन अत्र नहि मात्र उपादान कारणस्यैव किन्तु कारण सामान्यस्यैव ग्रहणं भवति। यद्यपि दीक्षितेन यद उदाहरणं दत्तं यद ब्रह्मणः प्रजाः प्रजायन्ते इति, यद्यपि प्रजानाम् उपादानं वेदांत मते प्रजानाम् उपादान कारणमेव ब्रह्म, परंच न हि सर्वेषां मते ब्रह्म उपादान कारणं यतो वा इमानि भूतानि जायन्ते इत्यादि स्थलेपि अनेनैव सूत्रेण पंचमी भवति। तत्र येषां मते उपादान कारणमेव न भवति, येषां यैः जनैः उपादान कारणं न स्वीक्रियते, तन्मते यतो वा इमानि भूतानि जायन्ते इत्यादि स्थले यत् पदात् कथं पंचमी। अथ च ब्रह्मणः प्रजाः प्रजायन्ते इत्यत्रापि भवतु वेदान्तनये प्रजानाम् उपादान कारणं ब्रह्म, किन्तु न हि सर्वेषां मते ब्रह्म उपादान कारणं भवति। केषाञ्चित् मते न्याय मते ईश्वरः निमित्त कारणम्, ईश्वरः निमित्त कारणमेव भवति, न तु उपादान कारणम्। एवं रीत्या यदि मात्र प्रकृतिपदेन उपादान कारणस्यैव ग्रहणं क्रियते चेत् तथा येषां मते उपादान कारणं भवत्येव नहि, यैः जनैः उपादान कारणं न स्वीक्रियते, तन्मते कथमत्र पंचमी। तन्मते निमित्त कारणम् आदाय एव पंचम्याः उपपादनं करणीयम्। अतः प्रकृतिपदेन कारण सामान्यस्य ग्रहणं वक्तव्यम्। उक्तं च भर्तृहरिणा वाक्यपदीये वाक्यकाण्डे यदा अस्य सूत्रस्य व्याख्यानं कृतं जनिकर्तुः प्रकृति इति सूत्रस्य, तदा उक्तं पूर्वावस्थाम् अजिहत् संस्पृशन् धर्ममुत्तमं सम्मूर्छित इव अर्थात्मा जायमानो अविधीयते। अनया कारिकया तैः प्रतिपादितं यद अत्र प्रकृतिपदेन कारण सामान्यस्य ग्रहणं न कर्तव्यम्। एवमेव उदाहरणमपि दत्तं श्रृंगात् सरः जायते। तो श्रृंगात् सरः जायते अत्र हि यद्यपि श्रृंगात् सरः जायते इत्यत्र यत् सरः विद्यते तस्य सरसः उपादान कारणं नास्ति श्रृंगः, किन्तु निमित्त कारणमपि नास्ति। किन्तु तत्र किं वक्तव्यं, समवायि कारणं भवितुमर्हति अथवा सरसः श्रृंगात् सरः उत्पद्यते एव। एवं रीत्या अत्र श्रृंग सरसोर मध्ये समवायि कारणं वक्तव्यम्। एवं रीत्या न हि अत्र यदि मात्र उपादान कारणस्यैव ग्रहणं स्यात् तदा श्रृंगात् सरः जायते इत्यादि प्रयोगानाम् उपपत्तिः न स्यात्। यद्यपि केनचित् उक्तं यद् सरसः अपि उपादान कारणं श्रृंगम् एव, येषां मते श्रृंगस्य सरसः उपादान कारणं श्रृंगम्, तन्मते उपादान कारणं मत्वैव पंचमी विभक्तिः, किन्तु समेषां मतं एकविधं नास्ति। एवं रीत्या आचार्येण उक्तं यदत्र कारणपदेन प्रकृतिपदेन कारण सामान्यस्य ग्रहणम्। अत्र हि एकम् उदाहरणं दत्तं वाल्मीकि रामायणस्य, यद् सुत वायोर् प्राक्केकेयीतः भरतः ततो अभूत् वायोर्जातः। तो प्राक्केकेयीतः भरतः ततो अभूत्, अत्र केकेयीतः भरतः ततो अभूत् वायोर्जातः। अत्र हि शरीर अथ च पुत्रस्य मध्ये या
पितृपुत्रयोर्मध्ये उपादान कारणं नास्ति, मातृपुत्रयोर्मध्ये उपादान कारणं नास्ति। एवं सति यदि उपादान कारणस्यैव ग्रहणं स्यात् तदा अत्र पंचमी विभक्ति न स्यात्, अतः कारण सामान्यस्य ग्रहणं कर्तव्यम्। अत्रापि केनचिदुक्तं यद् एकं सूत्रमस्ति अकर्तृणे पंचमी, यतोहि यदा इदं सिद्धान्तितं यद् प्रकृतिपदेन कारण सामान्यस्य ग्रहणं न भविष्यति, प्रकृतिपदेन उपादान कारणस्य ग्रहणं न भविष्यति, किन्तु कारण सामान्यस्य, तदा किम् अस्य अनुशासनस्य का आवश्यकता? यतोहि एकं सूत्रं विद्यते अकर्तृणे पंचमी, द्वितीयम् अपरमपि एकं सूत्रं विभाषा गुणे ऐस्त्रियाम्। तो विभाषा गुणे ऐस्त्रियाम् इत्यनेन अनुशासनेनापि गुणे एव हेतौ एव पंचमी विधीयते, अकर्तृणे पंचमी इति अनुशासनेनापि हेतौ एव पंचमी विधीयते, यथा जाड्यात् बद्धः। तो जाड्यात् बद्धः इत्यत्र विभाषा गुणे स्त्रियाम् इति सूत्रेण पंचमी, अथ च सतात् बद्धः इत्यत्र हि अकर्तृणे पंचमी इत्यनेन सूत्रेण पंचमी। तो अकर्तृणे पंचमी इत्यनुशासनेन यदा हेतौ एव पंचमी विधीयते, विभाषा गुणे स्त्रियाम् इत्यनेन सूत्रेण यदि हेतौ एव पंचमी विधीयते, तदा आभ्याम अनुशासनाभ्याम एव अत्र जनिकर्तुः प्रकृति इत्यादि स्थले पंचम्याः सिद्धे सति पंचम्याः सिद्धत्वे अस्य अनुशासनस्य का आवश्यकता इति न वक्तव्यम्। यतोहि अकर्तृणे पंचमी इत्यत्र हेतुपदेन ऋणस्यैव ग्रहणम्, विभाषा गुणे स्त्रियाम् इत्यनुशासनेन हेतुपदेन विभाषा गुणे ऐस्त्रियाम् इत्यनेन सूत्रेण हेतुपदेन गुणस्यैव ग्रहणम्, अन्येषां ग्रहणं न भवति। यदि अन्येषां ग्रहणं स्यात् तथा दुग्धात् दधि जायते, मृत्तिकाभ्यः घटः जायते, शृङ्गात् धनुर्जायते इत्यादि स्थले जनिकर्तुः प्रकृतिः इत्यनेनैव अनुशासनेन पंचम्याः साधनं कर्तव्यम्, न तु अकर्तृणे पंचमी अथ च विभाषा गुणे स्त्रियाम्। तस्मात् इदं जातम् इदं सिद्धं यद प्रकृतिपदेन कारणत्वस्यैव ग्रहणम्। अतएव उक्तं गदाधरेण यद् दण्डात् घटः जायते इत्यादयः अपि प्रयोगाः इष्यन्ते एव। एवं रीत्या इदं सिद्धं यद् प्रकृतिपदेन कारण सामान्यस्य ग्रहणम्। अग्रिमम् अनुशासनमस्ति भुवः प्रभवः। भुवः प्रभवः इत्यत्र हि भवनं भुवः प्रभवः इदमपि सूत्रं पदद्वयात्मकं। तत्र भवनं भूः संपदादित्वात् संपदादिभ्यः किप् इत्यनेन सूत्रेण भूधातोः यदा किप् प्रत्ययः क्रियते तदा षष्ठ्यैकवचने भुवः। अथ च प्रभवति अस्मात् इति प्रभवः, अथवा प्रभवति अस्मात् इति प्रभवः इत्यत्र हि प्रापूर्वक भूधातोः रिदो रप इत्यनुशासनेन अप प्रत्यय कृते सति प्रभवः इति सिद्ध्यति। एवं सति पदद्वयात्मकमिदं सूत्रं जनिकर्तुः प्रकृतिः इत्यस्मात् सूत्रात् कर्तृपदम् अनुवर्तते। यद्यपि एकयोग निर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति परिभाषया जनिकर्तुः प्रकृतिः इति समस्तस्य पदस्य अनुवृत्तिर्भवितव्या, किन्तु क्वचित् एकदेशोऽप्यनुवर्तते इयमपि एका परिभाषा वर्तते, यया परिभाषया एकयोग निर्दिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इत्यस्य बाधः भवति। अतः क्वचित् एकदेशोऽप्यनुवर्तते इति सिद्धान्तरीत्या अत्र मात्र कर्तृवाचकस्य पदस्यैव अथवा कर्तृपदस्यैव अनुवृत्तिरागच्छति। एवं सति सूत्रार्थः सम्पद्यते यद् भूधात्वर्थक्रियानिरूपितं यद् कर्तृत्वम्
तस्य कर्तुः प्रभवः अर्थात प्रथम प्रकाश स्थानम। तो भूधात्वर्थ क्रियानिरूपितं यद कर्तृत्वं तस्य कर्तृत्वस्य तस्य कर्तुः प्रथम प्रकाश स्थानम यत प्रथम प्रकाश स्थानम तत् प्रथम प्रकाश स्थान वाचकात् प्रातिपदिकात् पंचमी अपादान संज्ञा अपादानत्वाच्च पंचमी। अतएव उक्तम भवनं भूः भूः कर्तुः प्रभवस्तथा इति अत्यंत लघुवाक्येन सूत्रार्थः उक्तः यद् भवनं भूः भूकर्तुः प्रभवस्तथा। अनेन वाक्येन इदमेव तात्पर्यं ज्ञातव्यं यथा मया उक्तं यद् भूधातोः सम्पदादिभ्यः क्युप् इत्यनेन क्युप् प्रत्यये कृते सति भुवः षष्ठ्यैकवचने भुवः प्रभवति यस्मात् इति विग्रहे सति रिदोरप् इत्यनेन सूत्रेण अपप्रत्यये कृते सति प्रभवः जनिकर्तुः प्रकृतिः इत्यस्मात् सूत्रात् कर्तृपदस्य अनुवृत्तिः। अतः भूधात्वर्थक्रिया निरूपितं यत् कर्तृत्वं तस्य कर्तुः यत् प्रथम प्रकाश स्थानं। तो प्रथम प्रकाश स्थान बोधकम यत् पदम तस्य पदस्य तस्य प्रातिपदिकस्य अपादान संज्ञा अपादानत्वात् पंचमी। यथा उदाहरणं दत्तं हिमवतः गंगा प्रभवति। तो भूधात्वर्थ क्रिया निरूपितं कर्तृत्वं कुत्र विद्यते? गंगापदे। भूधात्वर्थस्य कर्ता कास्ति? तो भूधात्वर्थस्य कर्ता अस्ति गंगा इति पदम। तो भूधात्वर्थ क्रिया निरूपितं कर्तृत्वं विद्यते गंगा इति पदे। तस्याः गंगायाः प्रथम प्रकाश स्थानम् अस्ति हिमालयः। हिमालयः गंगायाः जनकः नास्ति। हिमालयात् गंगा न जन्यते, किंतु हिमालयः गंगायाः प्रथम प्रकाश स्थानम्। गंगायाः जननस्य कारणम् अन्यत् विद्यते। न तु हिमालयः गंगां जनयति, किंतु हिमालयः गंगायाः प्रथम प्रकाश स्थानं विद्यते। भूतले गंगायाः प्रथम दर्शनं हिमालये जातम्। अतएव जनिकर्तुः प्रकृतिः अनेन सूत्रेण हिमालयाद् गंगा प्रभवति हिमवतः गंगा प्रभवति इत्यादि स्थले जनिकर्तुः प्रकृति इत्यनुशासनेन पंचमी विभक्तेः प्राप्तिर्न भवति। यदि गंगायाः उत्पादकः स्यात् हिमालयः गंगायाः जनकः स्यात् हिमालयः तदा जनिकर्तुः प्रकृतीत्यनुशासनेनैव दण्डात् घटः जायते इत्यादिवत् पुत्रात् प्रमोदः जायते इत्यादिवत् अत्रापि जनिकर्तुः प्रकृतीत्यनुशासनेन पंचमी विभक्तिः स्यात्। पूर्वेणैव अनुशासनेन पंचमी विभक्तिः स्यात्। अस्य अनुशासनस्य वैयर्थ्यापत्तिः स्यात्। अतः अत्र हि प्रभवः इति पदेन न तु उत्पत्तिः, यद्यपि भूधातोः उत्पत्तिः अर्थः विद्यते। यत्र कुत्रापि कुलस्य वर्णनं विद्यते तत्र भूधातोः उत्पत्तिरूपः अर्थः निर्धारितः। यद्यपि भूधातुः सत्तायां विद्यते, तथापि रोहितः लोहितः आसीत् धुन्धुः तस्य सुतो भवत् इति वाल्मीकि रामायणे एकं पद्यं रोहितः लोहितः आसीत् धुन्धुः तस्य सुतो भवत्। तो धुन्धुः तस्य सुतो भवत् इत्यादि स्थले भूधातोः उत्पत्तिरूपः एव था, किन्तु अत्र प्रभवति पदेन या प्रभवति इत्यस्मिन् क्रियावाचके पदे यत् भूधातुः वर्तते तस्य भूधातोः उत्पत्तिरूपः अर्थः नास्ति, जन्मरूपः अर्थः नास्ति। अयमेव भेदः जनिकर्तुः प्रकृतिः भुवः प्रभवः इत्यनयोर्मध्ये। यदि यथा जनिधातुः भवतु प्रादुर्भावात्मकः किन्तु प्रादुर्भावः तत्र जन्म एव गृह्यते। यदि जन्मार्थकः उत्पत्त्यर्थकः एव स्यात्
भूधातुः अत्र तदा पूर्वसूत्रेणैव अपादानसंज्ञा स्यात् अस्य अनुशासनस्य न काचिद् आवश्यकता भविष्यति। एवं रीत्या प्रभवः इत्यनेन पदे प्रभवः इत्यस्य पदस्य प्रथम प्रकाशस्थानमिति अर्थः कर्तव्यः। एवं सति हिमवतः गंगा प्रभवति इत्यत्र हि न पूर्वसूत्रेण अपादानसंज्ञा प्राप्ता, अतः अस्य सूत्रस्य अस्य अनुशासनस्य आवश्यकता प्रतिभाति। हिमवतः गंगा प्रभवति इति। एवमेव अग्रिमम् अनुशासनं विद्यते यद् लेब लोपे कर्मणि अधिकरणे च। सिद्धांत कौमुद्यां दीक्षितेन उक्तं हिमवतः गंगा प्रभवति इत्यस्य अर्थः तत्र प्रकाशते इत्यर्थः। तत्र अर्थात हिमालये प्रकाशते न तो हिमालये उत्पद्यते इत्यस्याः अस्याः पंक्तेः इदमेव तात्पर्यं। दीक्षित कथनस्य इदमेव तात्पर्यं यद् गंगा हिमालयः गंगां न जनयति, किंतु हिमालयः गंगायाः प्रथम प्रकाशस्थानम्। अग्रिमम् अनुशासनम् अग्रिमं वार्तिकं विद्यते लेब लोपे कर्मणि अधिकरणे च। लेब लोपे अर्थात यस्मात् धातोः लेप प्रत्ययः तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वं तस्मिन् कर्मणि अथ च अधिकरणे च। कर्मणि अधिकरणे च का विभक्तिः? पंचमी विभक्तिः। इदानीमहं सिद्धांत कौमुदीं पाठयामि, अतः अन्येषु ग्रन्थेषु एतेषां सूत्राणाम् एतेषां वार्तिकाणां यद् व्याख्यानं वर्तते तद् व्याख्यानं नैव इदानीम् उपपादयामि। तो लेब लोपे कर्मणि अधिकरणे अर्थात यस्मात् धातोः लप प्रत्ययः लेबन्तो यो धातुः। तल्लेप प्रत्ययस्य प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यद् कर्मत्वम् अधिकरणत्वं च तस्मिन् कर्मणि अधिकरणे च पंचमी विभक्तिर्भवति। यतोहि अस्मात् कारणं किमस्ति यद् अस्मात् अयं दीर्घः व्युत्पत्तिवादस्य पंचमी कारक प्रकरणे अस्मात् अयं दीर्घः इति वाक्य प्रयोगम् आदाय महान् विचारः कृतः वर्तते। अस्मादयं तारः अस्मादयं दीर्घः। तो अस्मादयं दीर्घः इत्यत्र केन अनुशासनेन पंचमी इदं पदात् पंचमी विभक्तिर्भविष्यति? अस्मात् अयं तारः इदं पदात् केन अनुशासनेन पंचमी विभक्तिः भविष्यति इति महान् विचारः। तत्र ध्रुवमपायपादानम् इत्यनेन अनुशासनेन तत्र पंचमी विभक्तिः भवितुमर्हति न वा इति एतस्मिन् विषये महान् विचारः उपस्थापितः कृतः वर्तते। किन्तु यतः सिद्धांत कौमुदीं पाठयामि, अतः तान् विचारान् अहं परित्यजामि। एवं सति लेबन्त यो धातुः अर्थात लेप प्रत्ययस्य प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्मत्वम् अधिकरणत्वं च तस्मिन् कर्मणि अधिकरणे च पंचमी विभक्तिः। उदाहरणं यथा दत्तं यत् प्रसादात् प्रेक्ष्यते। प्रसादात् प्रेक्ष्यते इत्यत्र प्रसादम् आरुह्य प्रेक्ष्यते इत्यर्थः। तो प्रसादम् आरुह्य आंग पूर्वक रुह धातोः अक्त्वा प्रत्यय लेप कृते च सति आरुह्य इति क्रियावाचकं पदं सिद्धारूप क्रियावाचकं पदम्। एवं सति लेवन्त यो धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं कुत्र विद्यते? प्रसादे। तो यदा लेवलोपे लेवन्तस्य यदा लोपः भवति अर्थात लेप प्रकृतिभूतः यः धातुः अथ च लेप प्रत्ययस्य अर्थात प्रकृति प्रत्यय विशिष्ट समुदायस्य यदा लोपः अर्थात वाक्ये प्रयोगः नास्ति किन्तु तदर्थस्य प्रतीतिर्जायते, तदा यत् कर्म भवति तस्मिन् कर्मणि पंचमी। अतएव उक्तं प्रसादम् आरुह्य इति अर्थात प्रसादात् प्रेक्ष्यते। एवमेव आसनात् प्रेक्ष्यते इत्यत्र आसने उपविश्य प्रेक्ष्यते। तो आसनात् प्रेक्ष्यते आसने उपविश्य तद्धातु उपसर्ग किया विष धातुः
तद्धात्वर्थ क्रिया निरूपितम अधिकरणत्वं विद्यते आसनमिति पदम, अतः अत्र अधिकरणम् अस्ति। एवं सति उपविश्य इत्यस्य उपविश्य इत्यस्य वाक्ये प्रयोगाभावे आसने यतः अधिकरणत्वम् अतः अधिकरणवाचकात् प्रातिपदिकात् सप्तमी, अधिकरणवाचकात् प्रातिपदिकात् पंचमी, तो आसनात् प्रेक्ष्यते इति। एवमेव स्वसुरात् गृह्येति, उदाहरणम् अग्रिमम् उदाहरणं दत्तं यद् स्वसुरात् गृह्येति, तो स्वसुरात् गृह्येति इत्यत्र हि स्वसुरं वीक्ष्य गृह्येति। तो स्वसुरं वीक्ष्य इति, वीक्ष्य इत्यत्र लेवन्तं वर्तते वीक्ष्य इति, तद्धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते स्वसुरपदे। अतः यदा वीक्ष्य इत्यस्य प्रयोगः नास्ति, लेवन्तस्य प्रयोगः नास्ति, अतः लोपः। लोप इत्यस्य न केनापि सूत्रेण अत्र लोपः जातः, यतोहि लोप पदस्य अर्थः अदर्शनम्। येन केनापि प्रकारेण अदर्शनम् भवति चेत् लोपपदेनैव व्यवहारः। अत्र किञ्चित् अनुशासनं नास्ति, येन अनुशासनेन वीक्ष्य इत्यस्य लोपः, किन्तु वाक्ये प्रयोगः नास्ति, वाक्ये दर्शनं न भवति। तो यतः वाक्ये लेवन्तस्य दर्शनं नास्ति अतः अदर्शनं, तो यतः अदर्शनं अतः लोपपदेन उच्यते। एवं सति तो कर्मत्वं कुत्र? स्वसुरपदे, अतः स्वसुरपदात् पंचमी, तो स्वसुरात् गृह्येति। अग्रिमं यद् वाक्यं वर्तते गम्यमानापि क्रिया कारक विभक्तीनां निमित्तं। कारणम् अस्य वार्तिकस्य अस्य अनुशासनस्य तात्पर्यम् इदमस्ति यद् वस्तुतः अस्य अनुशासनस्य उद्भवः कथं जातः, कारणं अस्य अनुशासनस्य कथम् उद्भवः, उद्भवे कारणं किमस्ति। कारणमिदमस्ति यद् यद्यपि अस्माभिः वैयाकरणैः स्वीक्रियते यद् एका विभक्तिः कारक विभक्तिः भवति, अपरा विभक्तिः उपपद विभक्तिः भवति। कारकत्व संपादनाय क्रियायाम् अन्वयः अथवा क्रियायाः जनकता अवश्यमेव भवितव्या। यदि क्रियाजनकत्वं नास्ति अथवा दीक्षित मते क्रियान्वयित्वं नास्ति चेत तो कारकत्वं न भवितुमर्हति। न्यायवार्तिके अस्मिन् प्रसंगे एकः प्रसंगः कथितः यद् यथा शरीरस्य कस्यचिदपि शरीरस्य कृते अस्थि मांस रुधिर मज्जा इत्यादीनां समुदाय भूतं यत् शरीरं तस्य शरीरस्य कृते प्राणी इति व्यवहारः कदा भवति? यदा प्राणानां सम्बन्धः, यदा प्राणानां सम्बन्धः अस्मिन् शरीरे यदा प्राणानां सम्बन्धः तदा एव अस्य शरीरस्य कृते प्राणी इति व्यवहारः। यदि अस्थि मांस रुधिर मज्जा इत्यादीनां तत्त्वानां समुदायभूतं यत् शरीरं तस्मिन् शरीरे यदि प्राणानां सम्बन्धः नास्ति, यदि प्राणस्य सम्बन्धः नास्ति तदा प्राणी इति व्यवहारः न भवति। अतः शरीरस्य प्राणित्वव्यवहाराय प्राणस्य सम्बन्धः आवश्यकः। तथैव कस्यचिदपि प्रातिपदिकस्य कृते कारकत्वव्यवहाराय क्रियायाः सम्बन्धः आवश्यकः। भाष्यकारेणापि उक्तं यद् भवन्तः प्राणाः सन्ति न तु प्राणिनः। तो भवन्तः प्राणाः सन्ति अर्थात कारकस्य कस्यचिदपि प्रातिपदिकस्य कृते कारकत्वव्यवहारस्य कारणं किमस्ति, तत्त्वं किमस्ति, प्राणाः इति अर्थात किं तत्त्वं? तो तत्त्वम् इदमेव
यथा शरीरस्य कृते प्राणित्व व्यवहारः तदैव भवति यदा प्राणस्य संबंधः तदवत् वर्ण समुदाय रूपस्य प्रातिपदिकस्य वा अथवा कस्यचिदपि प्रातिपदिकस्य कारकत्व व्यवहारः तदैव भवति यदा क्रियया सह संबंधः अथवा नागेशरीत्या क्रियायाः जनकता विद्यते। क्रियाजनकत्वम् अन्वयित्वं वा यदि न भवति चेत् तदा तस्य प्रातिपदिकस्य कृते कारकत्व व्यवहारः न भवति। कारकत्व व्यवहारस्य कारणं क्रियान्वयित्वं जनकत्वं वा किन्तु किन्तु भाष्यकारेण यदा निमित्तात् कर्मयोगे इति वार्तिकस्य व्याख्यानं कृतं तदानीन्तनकाले इदं प्रतिपादितं यद क्वचित् अकारकेपि विभक्तिः अर्थात कारकत्वाभावेपि अकारकेपि अकारकस्यापि या अथवा अकारकेपि सप्तमी पंचमी इत्यादीनां विभक्तीनां विधानं भवति। तो यदि अकारकेपि भवति चेत् तदा मा भवतु क्रियान्वयित्वं मा भवतु क्रियाजनकत्वम्। अरे क्रियान्वयित्वाभावे क्रियाजनकत्वाभावे अकारकत्वं भविष्यति। अकारकेपि यदि कारक विभक्तिर्जायते एव तदा निमित्तात् कर्मयोगे इति वार्तिकस्य आवश्यकता नास्ति। कथं नास्ति आवश्यकता? यदा अस्य वार्तिकस्य व्याख्यानप्रसङ्गः आगमिष्यति तदा अहम् उपपादयिष्यामि। व्युत्पत्तिवादेपि सप्तमी कारके वीणायां तंत्रः इत्यादि अनेकानि उदाहरणानि दत्तानि यत्र अकारकत्वं मत्वैव सप्तम्याः उपपादनं कृतम्। एवमेव आख्यातोपयोगे इत्यस्मिन् सूत्रेपि भाष्यकारेण एकं प्रसंगम् उद्घाट्य कथितं यद क्वचित् अकारकेपि विभक्तिः। तो यदि अकारकेपि यदि विभक्तिः भवति चेत् अर्थात तस्मिन् वाक्ये क्रियायाः प्रयोगः न भवति। तो क्रियायाः प्रयोगाभावेपि यदि क्रियायाः प्रतीतिर्जायते तदा सा क्रिया भवति गम्यमाना क्रिया। तादृशस्थले एव अकारकत्व व्यवहारः। वीणायां शब्दः अस्ति। तो वीणायां शब्दः अस्ति भवतु सर्वं वाक्यं क्रियया परिसमाप्यते इति सिद्धान्तरीत्या अस्ति क्रियायाः तत्र अध्याहारः। जनिकर्तुः प्रकृति इति सूत्रस्य यदा व्याख्यानं गदाधर भट्टाचार्येण कृतं तत्र स्थलेपि कारकत्व उपपादनाय क्रियायाः अध्याहारः स्वीकृतः। किन्तु अतएव उक्तं क्वचित् यत्र क्रियायाः अध्याहारस्य आवश्यकता नास्ति। क्रियायाः अध्याहारस्य आवश्यकतायाः अभावेपि यदि विभक्तीनाम् उपपादनं कारक विभक्तीनाम् उपपादनं संभवति चेत् तदा का आवश्यकता क्रियायाः अध्याहारस्य। अस्य इदमेव तात्पर्यं ज्ञातव्यं यद् यस्य वाक्यस्य प्रयोगः अस्माभिर्क्रियते तस्मिन् वाक्ये क्रियावाचकं पदं नास्ति। क्रियावाचकस्य पदस्य अभावेपि यदि क्रियायाः प्रतीतिर्जायते तत्रापि पंचमी विभक्तिः अथवा सप्तमी विभक्तिः तत्तदस्थले उपपादितं। यतः अत्र पंचमी विभक्तेः प्रकरणं प्रचलति। तो यदि वाक्ये क्रियायाः प्रयोगः न भवति, क्रियायाः प्रयोगाभावेपि यदि क्रियायाः प्रतीतिर्जायते सापि क्रिया कारक विभक्तीनां निमित्तं भवति। एवं सति चिन्तयन्तु यदि वाक्ये क्रियायाः प्रयोगः नास्ति तत् किं क्रियान्वयित्वं भविष्यति? यतो हि अन्वयो नाम एक पदार्थ से अपर पदार्थे संबंधः।
तो यत्र कुत्रापि पदार्थद्वयस्य संबंधः तत्र संबंधिनोः सत्ता आवश्यकी। यदि संबंधिनोः सत्ता एव नास्ति चेत् तदा कथम एकस्य पदार्थस्य अपर पदार्थेन सह संबंधः। संबंधस्य कृते संबंधिनां सत्ता आवश्यकी। संबंधिनां सत्ताभावे नस्तत्र संबंधः भवितुमर्हति। अतः संबंधोपपादनाय संबंधिनां सत्ता आवश्यकी। यदि क्रियावाचकस्य पदस्य प्रयोगः एव नास्ति वाक्ये, क्रियावाचकस्य पदस्य वाक्ये उच्चारणमेव नास्ति, एवं सति कथं क्रियान्वयित्वं भवितुमर्हति। यदि क्रियान्वयित्वं नास्ति चेत् अकारकत्वम् आगतम्। यदा च अकारकत्वम् आगतं तदा कथं कारक विभक्तिः। तदेव प्रतिपादितं यद क्वचित् अकारकत्वेपि। तत्तदस्थले यह सिद्धान्तः उपपादितः वर्तते यद क्वचित् अकारकत्वेपि विभक्तीनां विधानम्। तद विचारं मनसि निधाय एव इदमनुशासनम् उक्तं यद गम्यमानापि क्रिया कारक विभक्तीनां निमित्तं। यथा कस्मात्त्वं। तो कस्मात्त्वं इत्यनेन उत्तरं दत्तं नद्याः। नद्याः इति नदी इति प्रातिपदिकं, पंचम्याः एकवचनं रूपं नद्याः। न काचित् अग्रे क्रिया विद्यते। यदि क्रिया न विद्यते तदा नदी पदार्थस्य तस्यां क्रियायाम् अन्वयः न भवितुमर्हति। क्रियायाः प्रयोगाभावे, संबंधिनः प्रयोगाभावे कथम् एकस्य पदार्थस्य संबंधः भवितुमर्हति। अतः अत्र कारकत्वं नास्ति, अकारकत्वम् अस्ति। अकारकत्वमपि यत्र कारक विभक्तेः अकारकत्वेपि कारक विभक्तेः प्रयोजकत्वं वर्तते। तदेव उक्तं गम्यमानापि क्रिया कारक विभक्तीनां प्रयोजितं, कारक विभक्तीनां निमित्तितं। गम्यमाना न तु प्रयुज्यमाना। गम्यमाना इति पदेन किं ध्वनयितुम् इच्छति। अर्थात गम्यमाना इत्यत्र हि सानच प्रत्ययः, कर्मणि सानच प्रत्ययः वर्तमानकाले। अतः वर्तमानकालिक क्रियायाः प्रयोगाभावेपि वर्तमानकालिक क्रियायाः गम्यमाने प्रतीयमानेपि। तो प्रतीयमानेपि इत्यनेन कथनेन गम्यमानापि इत्यनेन कथनेन इदं तु निश्चितं भवति यद तस्मिन् वाक्ये क्रियावाचकस्य पदस्य प्रयोगः नास्ति, क्रियावाचकस्य पदस्य उच्चारणं नास्ति। तो क्रियावाचकस्य पदस्य उच्चारणाभावेपि कारक विभक्तिर्भवति। सा च कारक विभक्तिः कुत्र जाता। किं तत्र कारकत्वस्य लाभः भवितुमर्हति। यदि क्रियावाचकस्य पदस्य उच्चारणमेव नास्ति, एकस्य संबंधिनः अभावे कथं संबंधः भवितुमर्हति। अतः अत्र अकारकत्वं। तदेव तत्र उक्तं क्वचित् अकारकत्वेपि। अयञ्च विषयः सप्तमे अधिकरणे च सप्तमी। तो सप्तमे अधिकरणे इति सूत्रस्य यदा व्याख्यानं गदाधरेण कृतं व्युत्पत्तिवादे तदानीन्तनकाले अयं विषयः उपपादितः। भाष्यकारेण निमित्तात् कर्मयोगे आख्यातोपयोगे इत्यादि स्थले उपपादितम्। काशिकाकारेण न्यासटीकायां निमित्तात् कर्मयोगे इत्यस्य यदा व्याख्यानं कृतं तदा अयं विषयः उपपादितः। एवं सति गम्यमानापि क्रियाकारक विभक्तीनां निमित्तं कस्मात्त्वं नद्याः। अत्र क्रिया नास्ति, अतः अकारकत्वम्। अकारकत्वेपि अत्र क्रियायाः प्रयोगाभावेपि क्रियायाः प्रतीतिर्जायते। एतावता तादृशक्रिया निरूपितम् अवधित्वं नदी पदे वर्तते, नदी एव वर्तते। अतः अत्र पंचमी विभक्तिः नद्याः आगतः इति। अग्रिमम् अनुशासनं वर्तते
यतश्च अध्वकाल निर्माणम ततः पंचमी। यतश्च, यतः इति पंचम्यन्तं, पंचम्यास्तसिल् इति विद्यते। तो यतः यस्मात् यस्याः अवधेः अध्व का अध्वनः कालस्य च निर्माणम् अर्थात् परिच्छेदः, ततः ततः किं भवति, तस्मात् प्रातिपदिकात् पंचमी। एतदनन्तरं द्वितीयम् अनुशासनम् उक्तं, वार्तिकम् उक्तं, तद्युक्तात् अध्वनः प्रथमा सप्तम्यौ। तद्युक्तात् तद्युक्तात् अध्वनः, तो तद्युक्तात् अर्थात् यतः, यतः कालस्य, यतः च अध्वनः व्यवच्छेदः भवति, निर्माणं भवति, तद्युक्तात् अध्वनः प्रथमा विभक्तिः अपि भवति, सप्तमी विभक्तिरपि भवति। उदाहरणं यतः एकमेव, अतः वार्तिकत्रयस्य व्याख्यानं कृत्वा एकमेव उदाहरणं दत्तम्। अग्रिमं च वार्तिकं विद्यते, कालात् सप्तमी च वक्तव्या, कालवाचकात् प्रातिपदिकात् सप्तमी विभक्तिर्भवति। यथा उदाहरणं दत्तं, वनात् ग्रामः योजनं योजने वा। तो वनात् ग्रामः योजनं योजने वा, तो योजन इति योजन इति मार्गवाचकं पदम्, योजन इति अध्वनवाचकं पदम्। एवं सति वनात्, तो यतः अर्थात् यस्मात्, यस्याः अवधेः अध्वनः परिच्छेदः भवति, कालस्य च निर्माणं भवति, परिच्छेदः भवति। कस्मात् भवति, वनात् भवति, अर्थात् वन रूपं यत् प्रातिपदिकं तत्प्रातिपदिकात् अवधेः प्रतीतिर्जायते। एवं सति ततः तो अवधिवाचकात् वन पदात् तो पंचमी जाता, किंतु ततः पंचमी पुनश्च योजनमिति योजनेति पदे, तो तद्युक्तात् अध्वनः, यानी अवधिवाचकं यत् पदं तत्पद संबंधी यः यत् अध्वन रूपं प्रातिपदिकं तस्मिन् प्रातिपदिके प्रथमा विभक्तिः भवति, अथ च सप्तमी विभक्तिः भवति। अतः यदा प्रथमा जाता तदा योजनं, यदा च सप्तमी जाता तदा योजने इति। अग्रिमं कालात् सप्तमी च वक्तव्या इत्यस्य उदाहरणं दत्तम्, आग्रहायणी मासे। तो मासे कार्तिक्याः आग्रहायणी मासे, तो कार्तिक्याः आग्रहायणी, अत्र हि कालस्य निर्धारणम्, अत्र हि कालस्य परिच्छेदः भवति। कार्तिक्याः आरभ्य अग्रहायणी अर्थात अमावस्या इत्यादि। एवं सति तदुत्तरं पदं विद्यते मासीति, तो अत्र कालवाचकं पदं मासीति पदम्, अतः अत्र कालात् सप्तमी च वक्तव्या। अनेन अनुशासनेन सप्तमी विभक्ति जाता, तो मासे कार्तिक्याः अग्रहायणी। अग्रिमम् अनुशासनं विद्यते, अन्यारादितर्ते दिक्शब्दान्त्युत्तर पदाजाहि युक्ते इति सूत्रम्। अत्र हि अन्यारादितर्ते दिक्शब्दान्त्युत्तर पदाजाहि युक्ते इति अनुशासनस्य कः अर्थः, किञ्च तात्पर्यम् इति अहम् इदानीं उपपादयामि। तो अत्र हि अन्य, आरात, इतर, रीते, दिक्शब्द, अंचुत्तरपद, आच, आहि एतैः योगे पंचमी विभक्तिर्भवति। तो एतैः योगे अर्थात सूत्र घटकानि यानि पदानि सन्ति, तेषु पदेषु मध्ये किंचिदपि एकं पदं यदि कस्यचिदपि एकस्य पदस्य यदि वाक्ये प्रयोगः विद्यते, तस्मिन् पदार्थे यस्य प्रातिपदिकार्थस्य सम्बन्धः तत्सम्बन्ध प्रतियोगिवाचकात् प्रातिपदिकादेव पंचमी विभक्तिः। अतएव उक्तम् एतैः योगे। पुनः पुनः मया उच्यते
बारं मया उच्यते कथ्यते वा यद् योगप्रयोगयोः मध्ये भवति कश्चन भेदः। यदा काशिकाकारेण उक्तं प्रयोगः शब्दवृत्तिधर्मः, शब्दस्यैव उच्चारणसम्भवात्, उच्चारणक्रियानिरूपितं कर्मत्वं शब्दे एव सम्भवति, अतः प्रयोगः शब्दवृत्तिधर्मः। योगः अर्थवृत्तिधर्मः, यतो हि सम्बन्धः एक पदार्थस्य अपर पदार्थे भवति, न तु एक पदस्य अपर पदे। तो यतः सम्बन्धः एक पदार्थस्य अपर पदार्थे भवति, अतः यत्र कुत्रापि तत्तद् सूत्रेषु वृत्तौ यदि योगः शब्दः आगतः तत्र सम्बन्धरूपार्थस्य बोधः, यदि प्रयोगः शब्दः आगतः तदा उच्चारणरूपार्थस्य बोधः। अतः योगप्रयोगयोर्मध्ये अयमेव भेदः। अत्र हि उक्तं यत् इत्येतैः योगे, अर्थात् एतेषां पदानां प्रयोगः यस्मिन् वाक्ये एतद् पद घटितं यद् वाक्यं तद् वाक्ये यस्य प्रातिपदिकार्थस्य एतैः पदार्थैः सह सम्बन्धः, तत् सम्बन्ध प्रतियोगिवाचकात् प्रातिपदिकात् पंचमी विभक्तिः भवति। यथा उदाहरणं तु अग्रे आगमिष्यति। अत्र एकः विचारः समुपस्थापितः दीक्षितेन यद् अन्य इत्यर्थग्रहणम्, अर्थात् अन्यारादितर्थे दिक्शब्दान्त्युत्तरपदाजाः युक्ते इत्यस्मिन् सूत्रे यद् अन्यपदं विद्यते तदन्यपदं स्वरूपबोधकपरं नास्ति। यद्यपि समरूपं शब्दस्य शब्दसंज्ञा इत्यनेन अनुशासनेन आनपूर्व्यः बोधकः एव भविष्यति इति आनपूर्वी बोधकत्वं प्राप्तं, किन्तु दीक्षितेन कथयति यत् अन्यपदम् अत्र अन्यपदं न स्वरूपपरं किन्तु अर्थपरम्, अर्थात् अन्य शब्दस्य यः अर्थः तदर्थकाः ये शब्दाः भवन्ति तेषां शब्दानां वाक्यप्रयोगे सति तैः अर्थैः सह यस्य प्रातिपदिकार्थस्य सम्बन्धः तदर्थवाचकात् प्रातिपदिकादपि पंचमी विभक्तिः कर्तव्या। अतः घटात् भिन्नः पटः, एवमेव देवदत्तात् विलक्षणः यज्ञदत्तः। तो अत्र देवदत्तात् विलक्षणः घटात् भिन्नः अत्र नास्ति अन्यपदं, किन्तु अन्यपदस्य यः अर्थः तत्समानार्थकः एव भिन्नपदम्, अन्यपदस्य यः अर्थः तत्समानार्थकः एव विलक्षणपदम् इति। अतः यतः अन्यपदार्थ संबंध प्रतियोगी वाचकात् प्रातिपदिकात् यथा पंचमी तथा विलक्षण रूपार्थ संबंध प्रतियोगी वाचकात् प्रातिपदिकादपि भिन्न रूपार्थ बोधकात् प्रातिपदिकात् भिन्न रूपार्थ बोधके यस्य प्रातिपदिकार्थस्य संबंधः तत्संबंध प्रतियोगी वाचकात् प्रातिपदिकादपि पंचमी विभक्ति भवति। तदेव कथितम् अन्य इति अर्थग्रहणम्। परञ्च यदि अन्य इति अर्थग्रहणम् आनपूर्व्याः बोधकं नास्ति तो अन्य समानार्थकः एव अस्मिन् सूत्रे इतर पदमपि विद्यते। अन्य आरात इतर, तर्हि यः अर्थः इतर शब्दस्य सः एव अर्थः अन्य शब्दस्य, अतः अन्य समानार्थकः इतर पदम्। तो यदि अन्य समानार्थकः एव इतर पदं विद्यते तदा अन्य ग्रहणादेव ग्रहण संभवे, सूत्रे यस्मिन् इतर पदस्य ग्रहणं न कर्तव्यम् इति प्रश्नं मनसि निधाय उक्तम् इतर ग्रहणं प्रपंचार्थं पचि विस्तारे अर्थात विस्तारार्थम पचि विस्तारे धातु प्रपंच शब्दः विस्तारपरः। तो इतर ग्रहणं प्रपंचार्थम, तर्हि यदि प्रपंचार्थमेव विद्यते
तदा किमर्थम अस्मिन् सूत्रे ग्रहणं कृतं वर्तते? अस्मिन् विषये विचारः वर्तते। पूर्वमहम् अस्य सूत्रस्य उदाहरणानि कानि सन्ति, कथञ्च तत्र पंचमी इति उपपादनानन्तरम् वस्तुतः इतरग्रहणं प्रपञ्चार्थमेव अथवा भवति कश्चन भेदः अन्य इतर पदार्थयोर्मध्ये, अस्मिन् विषये विचारं करिष्यामि। पूर्वं इतर दीक्षित रीत्या इतर ग्रहणं प्रपञ्चार्थम् अर्थात नास्ति आवश्यकता इतर ग्रहणस्य, तत्र प्रयोजनमपि दत्तं यद् अन्यः भिन्नः इतरः। तो कृष्णात् अन्यः, कृष्णात् भिन्नः, कृष्णात् इतरः। तो कृष्णात् भिन्नः, कृष्णात् इतरः, कृष्णात् अन्यः इत्यत्र हि कृष्ण पदार्थस्य अन्य पदार्थेन सह अथ च कृष्ण पदार्थस्य भिन्न पदार्थेन इतर पदार्थेन वा संबंधः, तत्संबंध प्रतियोगिवाचकं पदम कृष्णेति पदम, अतः कृष्ण पदात् पंचमी, अतः कृष्णाद् अन्यः, कृष्णाद् भिन्नः, कृष्णाद् इतरः इति। अन्यारात् इतरिति जातम्, इधर आरात् इति पदमातम्। आरात् बनात्, आरात् इत्यस्य अर्थः, आरात् इति शब्दस्य अर्थः दूरान्तकार्थिको षष्ठ्यन्नतरस्याम् इति एकं सूत्रं वर्तते। अतः आरात् शब्दः दूरान्तिकार्थे, दूर अर्थे, अंतिक अर्थे, अंतिक समीपे, तो समीप रूपार्थ बोधकं पदम आरात् इति पदम तस्तत् पदार्थे वन पदार्थस्य संबंधत्वात्, वन पदार्थस्य संबंधसत्वात् वन पदार्थ सप्तमी। एवमेव आरात् बनात् इति जातम्। एवमेव रीते कृष्णात्, रीति इति शब्दः वर्जन रूपार्थ बोधकं, बोधकः रीति इति शब्दः अव्यय पदञ्च वर्तते। एवं सति वर्जन रूपार्थ बोधके रीति पदार्थे यस्य प्रातिपदिकार्थस्य कृष्णीति प्रातिपदिकार्थस्य संबंधः विद्यते। एवं सति प्रतियोगिवाचकं पदं कृष्णीति पदम्, अतः तस्मात् प्रातिपदिकात् पंचमी कृष्णात् रीते इति। एवमेव अन्यारादितर्थे दिक् शब्दस्य उदाहरणं प्रदीयते। यद् ग्रामात् पूर्वः, तो ग्रामात् पूर्वः पूर्व शब्दः दिशावाचकः, अतः दिशावाचकेन प्रातिपदिकार्थेन पूर्व पदार्थेन सह ग्राम पदार्थस्य संबंधः, अतः पंचमी। अग्रे उक्तं यद् किम दिशा शब्दः किम दिशा शब्दः अपि आनुपूर्वी रूपार्थस्यैव बोधकः, अथवा कश्चित् अथवा अर्थपरः। यदि आनुपूर्वी रूपार्थ बोधकः स्यात् तदा दिशा शब्दस्य उपादाने पंचमी स्यात्, न तु दिशा रूपार्थ बोधकानि यानि पदानि सन्ति पूर्व दक्षिण उत्तर इत्यादीनि पदानि, तत्तद पदानाम् उच्चारण घटित वाक्ये वा पंचमी विभक्ति न स्यात्। अतः दिशा शब्दोऽपि अत्र न स्वरूपपरः किन्तु अर्थपरः। तत्र दिशि दृष्टः शब्दः दिक् शब्दः, तो दिशि दृष्टः शब्दः दिक् शब्दः, यतो हि पूर्व शब्दः दिशावाचकः अपि वर्तते, पूर्व शब्दः अवयववाचकः अपि वर्तते, कायपूर्वः। एवं सति पूर्व शब्दः दिशावाचकः अपि, पूर्व शब्दः कायवाचकः अपि, पूर्व शब्दः अवयववाचकः अपि। तो किं तर्हि यत्र दिशावाचकः शब्दः पूर्व शब्दः विद्यते तत्रैव पंचमी, अथवा अवयववाचकः पूर्व शब्दः किं तत्रापि सप्तमी, तत्रापि पंचमी। यतः पूर्व शब्दः भवतु अवयववाचकः किन्तु तत्रापि पंचमी विभक्तिः इष्टा। एतदर्थमेव व्याख्यानं करोति यद् दिशि दृष्टः शब्दः दिक् शब्दः।
तो दिस एवं एवं सति अर्थात अक्ता प्रत्यय भूतकाले एवं सति भूतकालिक ज्ञान विषय है। अर्थात इदानीन्तन काले नास्ति दिशावाचकः शब्दः पूर्वशब्दः। यदि कदाचित् दिशारूपे अर्थे सः शब्दः दृष्टः अस्ति तदापि पंचमी विभक्ति ही वक्तव्या। तदेव उक्तं दिशि दृष्टः शब्दः दिक्शब्दः तेन सम्प्रति देशकालवर्तिनां योगेपि देशवाचकः कालवाचकः कालवाचकः यदि पूर्वशब्दः देशवाचकः यदि पूर्वशब्दः तत्रापि पंचमी विभक्ति भवति। यथा चैत्रात् पूर्वः फाल्गुनः। तो चैत्रात् पूर्वः फाल्गुनः इत्यत्र अत्र ही पूर्वशब्दः कालवाचकः। एवं सति कालवाचकः यः पूर्वशब्दः यद्यपि नास्ति दिशावाचकः तथापि दिशदृष्टः कदाचित् दिशावाचकः आसीत्। इदानीं चैत्र फाल्गुनयोः मध्ये समभिव्याहारात् न भवति दिशावाचकः किन्तु कालवाचकः, किन्तु कदाचित् आसीत् दिशावाचकः। अतः इदानीं दिशावाचकत्वाभावेपि कालवाचकस्य सत्त्वेपि पूर्वपदार्थ संबंध प्रतियोगी वाचकात् चैत्रपदादपि पंचमी चैत्रात् पूर्वः फाल्गुनः। यथा मया उक्तं किम अवयववाचकः अपि पूर्वशब्दः विद्यते। किम अवयववाचके अवयववाचकः यत्र पूर्वशब्दः वाक्ये उच्चरितं वर्तते किं तत्रापि पंचमी इष्टा। तदा कथयति अवयववाचि नियोगे तु न। अवयवरूपार्थवाचकः यदा पूर्वशब्दः तदा पंचमी न भवति। प्रमाणं किमस्ति? न हि कथनमात्रेण वस्तुसिद्धि प्रमेय सिद्धि प्रमाणात् भवति। तत्र प्रमाणं प्रदीयते यद् तस्य परमाम्रेडितम् इति निर्देशात्। तो तस्य परमाम्रेडितम् इत्यत्र हि तत्पदं तस्य इति षष्ठ्यन्तत्वेन उच्चारितं कृतं षष्ठ्यन्तत्वेन पाणिनिना। अतः अत्र अवयववाचकः यदा पूर्वशब्दः तदा न पंचमी विभक्तिः तस्य परमाम्रेडितमिति निर्देशात्। पूर्वं कायस्य, तो कायस्य पूर्वम् अत्र अवयववाचकः, अतो अत्र न पंचमी। अंचुत्तरपदस्य उदाहरणं दीयते। अंचुत्तरपदस्य तु दिक्शब्दत्वेपि यद्यपि एतस्य तात्पर्यमिदं वर्तते यद् यस्मात् प्रातिपदिकात् अर्थात यत् प्रातिपदिकम् अंचुत्तर पदम विद्यते प्रापूर्वक अंचु धातोः प्रत्यय कृते सति यह शब्दः निष्पद्यते सः शब्दः दिशावाचकः यथा प्राक् इति। यदि प्राक् शब्दः दिशावाचकः तदा दिशावाचकत्वेनैव दिक्शब्दत्वेनैव तत्र पंचमी विभक्तिः सिद्धा। पुनः पृथक् प्राक् पदस्य या अंचुत्तर पदस्य पृथक् उपादानं किमर्थं कृतं तत् प्रतिपादयति यद् अंचुत्तर पदस्य तु दिक्शब्दत्वेपि षष्ठ तसर्थ इति षष्ठीं बाधितुं पृथक् ग्रहणम्। अर्थात षष्ठ तसर्थ प्रत्ययेन इत्येकं सूत्रमस्ति। येन हि दक्षिणोत्तराभ्याम् अतसुच् इति सूत्रम् अग्रे आगमिष्यति। तस्यैव सूत्रस्य अत्र ग्रहणम्। अतः षष्ठ तसर्थ प्रत्ययेन इत्यनुशासनेन इत्यनेन षष्ठी विभक्तिः प्राप्ता। तां षष्ठीं बाधितुं अंचुत्तर पदस्य पृथक् ग्रहणम्। उदाहरण दत्तं प्राग प्रत्यग वा ग्रामात्, ग्रामात् प्राग ग्रामात् प्रत्यग। तो ग्रामात् प्राग ग्रामात् प्रत्यग इति अत्र ही षष्ठी अतसर्थ प्रत्ययेन इत्यनेन अनुशासनेन अत्र षष्ठी विभक्ति प्राप्ता। तां षष्ठीं बाधितुम् अत्र अंचुत्तर पदस्य ग्रहणं कृतं वर्तते। एवमेव आच् इति
आच प्रत्ययन्तः यथा दक्षिणा शब्दः तो दक्षिणा ग्रामात्, तो ग्रामात् इति ग्रामात् दक्षिणा, आहि प्रत्ययन्तः ग्रामात् दक्षिणा हि, अत्र ही आहि प्रत्ययः वर्तते। एवमेव एषां पदानाम् अस्मिन् सूत्रे परिगणनं नास्ति। तत्रापि क्वचित् पंचमी विभक्तिः दृश्यते, यथा अपादाने पंचमी इत्यस्मिन् सूत्रे कार्तिक्याः प्रभृति इति वाक्य प्रयोगः। तो कार्तिक्याः प्रभृति, यद्यपि प्रभृति पदस्य उपादानम् अस्मिन् सूत्रे नास्ति, यद्यपि प्रभृति पदस्य परिगणनम् अस्मिन् सूत्रे नास्ति, तथापि यतः भगवता भाष्यकारेण प्रभृति योगे पंचमीं विभक्तिं विधाय वाक्य प्रयोगः कृतः, अतः तद्भाष्य प्रामाण्यात् प्रभृति योगेपि पंचमी कार्तिक्यः प्रभृति तदेव उक्तम्। भाष्य प्रयोगात् प्रभृत्यर्थ योगे पंचमी, भवात् प्रभृति आरभ्य वा सेव्यो हरिहिति, तो भवात् प्रभृति इति। अपच एकं सूत्रमस्ति अपपरिबहिरञ्च वः पंचम्याः, अनेन सूत्रेण समास विधानं क्रियते। यदि एतेषां योगे पंचमी विधानमेव न भविष्यति अनुशासनाभावात्, यदि पंचमी विधानं न भविष्यति चेत् तदा पंचमीं विभक्तिम् उद्दिश्य यत् समास विधानं कृतं तत् समास विधानस्य वैयर्थ्यापत्तिः। अतः अपपरिबहिरञ्च वः पंचम्याः इत्यनेन अनुशासनेन समास विधान ज्ञापकात् इदमपि ज्ञाप्यते यद बहिर्योगेपि पंचमी विभक्तिः भवति। तदेव उक्तम् अपपरिबहिरञ्च वः इति समास विधान ज्ञापकात् बहिर्योगेपि पंचमी ग्रामात् बहिः इति उदाहरणानि सन्ति अस्य अनुशासनस्य। इदानीम् एकः विचारः यत् सूत्रे अस्मिन् अन्यशब्दः अर्थपरः, यदि सूत्रे अस्मिन् अन्यशब्दः अर्थपरः तदा इतरग्रहणं प्रपञ्चार्थम् इति दीक्षितेन उक्तम्। यतोहि अन्य इतरयोः समानार्थकत्वात् अन्यतरेणैव उपादाने कार्यसंभवे उभयोर उपादानं व्यर्थम्, अतः एकस्यैव पदस्य उपादानं कर्तव्यम्। अतः किन्तु कर्तव्यम् एकस्यैव पदस्य उपादानं, परञ्च पदद्वयस्य उपादानं कृतं भगवता पाणिनिना, तो किं प्रपञ्चार्थमेव अथवा अन्यत्वा किमपि प्रयोजनं विद्यते अस्ति अस्मिन् विषये विचारः। तत्र केनचित् उक्तम् इति पूर्वपक्षम् उपस्थाप्यैव उक्तं यद् अन्यपदेन तदर्थकत्वविवक्षणे तत्समानार्थक इतरपदोपादानवैयर्थ्यमिति इति पूर्वपक्षः। अन्यपदेन तदर्थकत्वविवक्षणे अर्थात् अन्यपदं सूत्रे पठितं यदन्यपदं तदन्यपदं यदि भिन्नार्थकः एव चेत् तदा तदर्थकत्वविवक्षणे तत्समानार्थक अन्य शब्द समानार्थकं यत् इतरपदं तद इतरपदोपादानम् उपादानवैयर्थ्यम्। एवं सति एवं मत्वैव उक्तं दीक्षितेन प्रपञ्चार्थमिति। परञ्च केनचिद् आचार्येण उक्तं यत् न अन्यपदम् अन्योन्याभावस्य बोधकः। सूत्रे अन्यपदम् अन्योन्याभावस्य बोधकः, अथ च इतरपदं पृथक्त्वरूपगुणविशिष्टार्थपरः। एवं सति एकं पदं पृथक्त्वरूपगुणविशिष्टार्थपरः, एकञ्च पदम् अन्योन्याभावपरः। तो यदि एकं पदं
उभयोः समानार्थकत्वं मत्वा वैयर्थ्यापत्तिः उपपादिता। परञ्च यदि उभयोः समानार्थकत्वं न भवितुमर्हति केनचित् कारणेन तदा न वैयर्थ्यापत्तिः। वैयर्थ्यापत्त्यभावे इतरग्रहणं प्रपञ्चार्थमिति समाधानं नैव समीचीनं प्रतिभाति स्थूलदृष्ट्या। तत्र हि अन्यपदम् अन्योन्याभावपरम् अथ च इतरपदं पृथक्त्वरूपगुणविशिष्टार्थपरम् एवं सति उभयोः भिन्नार्थकत्वम् आगतम्। सति भिन्नार्थकत्वे उभयोः पदार्थयोः भिन्नार्थकत्वे सति न प्रपञ्चार्थं किन्तु सार्थकम् एव। परञ्च यदि इतरपदम् उभयोर्मध्ये किञ्चिदपि एकं पदं यदि पृथक्त्वरूपगुणविशिष्टार्थपरः चेत् तदा पृथग्विनानानाभिस्तृतीयान्नतरस्याम् इत्यस्मिन् सूत्रेऽपि यद् पृथक् पदम् उच्चरितं तस्य पृथक् पदस्यापि तत् पृथक् पदमपि पृथक्त्वरूपगुणविशिष्टार्थपरम् एव। एवं सति यदि अस्मिन् सूत्रे अन्य इतर पदार्थयोः भिन्नार्थत्व संपादनाय अन्य पदम अन्योन्याभावपरम्, अन्योन्याभाव नाम भेदः, अन्योन्याभावपरम् अथ च इतरपदम् अथवा इतरपदम् पृथक्त्वगुण विशिष्टार्थपरं चेत् तदा भवतु भिन्नार्थकता अत्र। परञ्च अग्रिमं यदनुशासनं विद्यते यद् पृथग्विनानानाभिस्तृतीयान्नतरस्यां तस्मिन् सूत्रे यद् पृथक् पदम् उच्चारितं तच्च पदं पृथक्त्वरूपगुणविशिष्टार्थपरमेव। एवं सति तस्मिन् अनुशासने पृथक् पदस्य वैयर्थ्यापत्तिः। अतः अत्र भेदः न करणीयः इति कश्चन पक्षः। तं पक्षं मनसि निधाय उत्तरयति यत् पृथग्विनानानाभिस्तृतीयान्नतरस्याम् इत्यस्मिन् सूत्रे यद् पृथक् पदं विद्यते तत्तु न पृथक्त्वरूपगुणविशिष्टार्थपरम् परञ्च तत्तु असाहित्यरूपार्थबोधकम्। पूर्वं साहित्यं किं भवति? तो साहित्यं भवति एक क्रियान्वयित्वम्। परस्पर साकांक्षितानां पदानाम् एक क्रियान्वयित्वं यत्र भवति तत्रैव साहित्य व्यवहारः। सह युक्त्य प्रधाने इत्यत्र सह शब्दः साहित्यपरः, तत्र साहित्यस्य व्याख्यानं कृतं यद् एक क्रियान्वयित्वम्। किन्तु पृथक् इति पदम् असाहित्यपरः। पृथक् पदमिति असाहित्यपरः। यथा चन्द्रात् पृथगपि अनङ्गः दुनोति। तो चन्द्रात् पृथगपि अनङ्गः दुनोति इत्यत्र दुनोति क्रियायाम् अनङ्ग पदार्थस्य अन्वयः, चन्द्र पदार्थस्य पृथक् पदार्थे अन्वयः। एवं सति चन्द्र अनङ्गयोः परस्पर सापेक्षत्वेपि एक क्रियायाम् अन्वयित्वाभावात् अत्र साहित्यं नास्ति, असाहित्यं जातम्। अतएव अत्र पंचमी। एवं सति चन्द्रात् पृथगपि अनङ्गः दुनोति इत्यादि स्थले पंचमी उपपादनाय पृथग्विनानानाभिस्तृतीयान्नतरस्याम् इत्यस्मिन् सूत्रे यत् पृथक् पदम् उच्चरितं विद्यते तत् पृथक् पदम् असाहित्यपरम्, असाहित्यरूपार्थस्य बोधकः सः शब्दः। एवं सति अन्यारादितरतेदिक शब्दाञ्चोत्तरपदाजाः युक्ते इत्यस्मिन् सूत्रे तु पृथक्त्वरूपगुणविशिष्टार्थबोधकः। एवं सति न उभयोः समानार्थकत्वम्। पृथग्विनानानाभिस्तृतीयान्नतरस्याम् इत्यस्मिन् सूत्रे यत् पृथक् पदं तेन पृथक् पदार्थेन सह अत्र हि यत् पृथक्त्वरूपगुणविशिष्ट बोधकं विशिष्टरूपार्थबोधकं पदं
तस्मात् अर्थात् तदर्थात् सह अर्थः भिन्नः, अतः समानार्थकत्वं नास्ति। एवं सति अस्मिन् सूत्रे पृथक्त्व रूप गुण विशिष्टार्थ रूप बोधकत्व स्वीकारेपि पृथक् विना नानाभिस्तृतीयान्यतरस्यामिति सूत्र घटितं सूत्र पठितं पृथक् पदस्य पठितस्य पृथक् पदस्य नवैयर्थ्यापत्तिः। अपि च अत्र अन्य इतरयोर्मध्ये भेद भिन्नार्थकत्व संपादनेन भिन्नार्थकत्व संभवे च अत्रापि नवैयर्थ्यापत्तिः अन्यतरपदस्य नवैयर्थ्यापत्तिः एवं मत्वा केनचित् आचार्येण समाधानं दत्तम्। अतः दीक्ष्यतेन यदुक्तं यद् इतरग्रहणं प्रपञ्चार्थं तत्तु न सम्यक् प्रतिभाति इति तेषाम् आक्षेपः। परञ्च विचारणीयं यत् अन्य इतरयोः मध्ये अन्य इतर पदयोः एकस्य अन्योन्याभाव विशिष्टार्थक परत्वात् इति पंक्तिः। तो अन्य इतर पदयोः एकस्य अन्योन्याभाव विशिष्टार्थक परत्वात् किं पदं विशिष्टार्थ अन्योन्याभाव विशिष्टार्थक परत्वात् इत्यत्र हि अन्य इतर पदयोः एकस्य किं पदमस्ति, एकं पदमस्ति अन्यः इति पदम्, अपरञ्च पदमस्ति इतर इति पदम्। कस्य अन्योन्याभावरूपार्थस्य बोधकः इति स्वीक्रियते? अन्यपदस्य। यदि अन्यपदम् अन्योन्याभावरूपार्थबोधकः चेत् तदा घटो न पटः इत्यत्रापि घटपदात् पंचम्याः आपत्तिः। यतोहि नयपदम् अत्र घटो न पटः इत्यत्रापि नयपदम् अन्योन्याभावरूपार्थभेदबोधकः एव, अन्यः इति पदमपि अन्योन्याभावरूपार्थभेदबोधकः एव। एवं सति अन्यपदार्थस्य नयपदार्थस्य च समानार्थकत्वेन यथा अन्यपदार्थसंबंध प्रतियोगिवाचकात् प्रातिपदिकात् पंचमी तथा घटो न पटः इत्यत्रापि अन्योन्याभावरूपार्थबोधकं यतन इति पदं तदर्थभेदे घटपदार्थस्य स्वप्रतियोगित्वसंबन्धेन अन्वयः। एवं सति न भेदार्थ अन्वयी यत घटपदं तत्प्रतियोगिवाचकात् घटपदात् अत्रापि पंचमी विभक्तिः वक्तव्या, अत्रापि पंचमी विभक्तिः भविष्यति। यदि अन्य पदस्य अन्यारादितर्तेदिक शब्दांचि उत्तरपदाजा हि युक्ते इत्यस्मिन् सूत्रे अन्य पदम् अन्योन्याभावरूपार्थ बोधकमिति स्वीक्रियते तदा घटो न पटः इत्यत्रापि घटपदात् अपि पंचमी विभक्तेः आपत्तिर्भविष्यति। तत्रापि समाधानमुक्तम् यत् नयपदं मात्र भेदबोधकः अन्योन्याभावबोधकः, किन्तु अन्यपदं न हि मात्र अन्योन्याभावबोधकः किन्तु अन्योन्याभाव विशिष्टार्थबोधकः। एवं सति अन्योन्याभाव विशिष्टार्थकम अन्निति पदम मात्र अन्योन्याभाव बोधकम नैति पदम। अतः नैति पदम मात्र भेद बोधकः, अन्निति पदम अन्योन्याभाव विशिष्टार्थ बोधकम। अतः नयपदम अन्योन्याभाव मात्रवाचकम, अन्यपदंच अन्योन्याभाव विशिष्टार्थ बोधकम। एवं सति उभयोः मध्ये नयान्ययोर्मध्ये समानार्थकत्वाभावे यथा अन्यपदार्थ संबंधी प्रतियोगिवाचकात् प्रातिपदिकात् पंचमी न तथा
नयर्थ संबंध प्रतियोगी वाचकात् प्रातिपदिकात् पंचमी। अतः न काचिदापत्ति ही परंच यदि अन्य पदम अन्योन्याभाव विशिष्टार्थ परम भविष्यति चेत इतर पदमपि तस्य इतर पदस्यापि सहैव अर्थः तदा पुनः पृथक पृथक उपादानस्य वैयर्थ्यापत्तिर् भविष्यति। अथवा इदमपि वक्तुं शक्यते यद् नय पदम निपात पदम एवंच अन्य पदंच निपात पदं नास्ति। एवं सति नयोपस्थापितः यः अभावः तस्य अभावस्य निपातार्थत्वेन नामार्थे प्रतियोगिभूत घटादौ स्वप्रतियोगित्व संबंधेन घटस्य अनियोगिभूतस्य पटस्य च स्वानियोगित्व संबंधेन अन्वयः। एवं सति नय पदम मात्र अन्योन्याभाव मात्र वाचकत्वं जातम्। अथ च नय पदम अथ च पृथक पद इतरिति पदंतु पृथक्त्वगुण विशिष्ट रूपार्थबोधकम्। अथ च अन्य पदम न नय अन्य पदंच न निपातार्थ अन्य पदंच निपात पदं नास्ति। एवं सति यत्र निपातवाचकं नैति पदं विद्यते तत्र न पंचमी। यत्र च अन्य पदं विद्यते तत्र च पंचमी। कारणं किमस्ति? यदि एवं भेदः क्रियते यद् अन्य पदम अन्योन्याभाव विशिष्ट बोधकम नय पदंच अन्योन्याभाव मात्र बोधकम। एवं सति यत्र नय पदम विद्यते तत्र न पंचमी यत्र च अन्योन्याभाव विशिष्ट रूपार्थ बोधकम अन्यति पदम तत्रैव पंचमी। यदि एवं स्वीक्रियते तदा इदमेव आगतम यद अन्य पदम समानार्थ अन्य पदम स्वरूप परं नास्ति किंतु अर्थपरम। अर्थपरत्वेपि इतर पदस्य वैयर्थ्यापत्ति न जाता। तकिं दीक्षितेन यदुक्तं यद इतर ग्रहणं प्रपंचार्थम तद असंगतम अस्ति नास्ति असंगतम। कारणं किमस्ति? यदि अर्थपरत्वेन स्वीक्रियते इतर पदस्य तदा एको अन्यार्थे पधाने केवले प्रथमे तथा एक शब्दः अपि अन्यार्थकः। त एक शब्दस्य अन्यार्थकत्वे घटाद अन्यः इतिवत् घटाद एकः इत्यपि प्रयोगापत्तिः। तो यदि घटाद अन्यः इतिवत् घटाद एकः इति प्रयोगापत्तिः तो घटाद एकः इति प्रयोगापत्ति वारणाय यत्र अन्य शब्दस्य उच्चारणं तत्रैव पंचमी न तु अन्य पदस्य अन्योन्याभाव विशिष्टार्थ बोधकत्वमादाय पंचम्याः उपपादनं नय पदस्य च मात्र भेद रूपार्थ बोधन मात्र भेद रूपम अर्थम आदाय पंचम्याः निवारणमिति न वक्तव्यम्। एवं सति घटादेकः इति प्रयोगापत्ति वारणाय अन्य पदम स्वरूप परम एव इत्येव तात्पर्यं केनचिद आचार्येण उक्तम्। अस्मिन् विषयेपि अग्रे महान् विचारः यद् भिन्नः यत् किमर्थं स्वरूपग्रहणं किमर्थं अर्थपरत्वं स्वीक्रियते यतो हि घटात् भिन्नः इत्यत्र भिद धातुः तद्भिद धात्वर्थक्रिया निरूपितं कारकत्वं विद्यते घट इत्यस्मिन् पदे तत्र घटपदात् ध्रुवमपायपादानमित्यनुशासनेनैव पंचमी भविष्यति। किमर्थम् अन्यार्थकत्वं स्वीक्रियते इत्यादि अपि एकः विचारः कृतः वर्तते। तं विचारम् इदानीं
नोपस्थापयामि यतोहि पूर्वं यथा मया उक्तं यद् सिद्धान्तकौमुद्याः एव पाठनं करणीयमस्ति। अतः इतरग्रहणं प्रपञ्चार्थम् इति विषये यः कश्चन लघुविचारः मनसि आसीत् तं विचारमेव अहम् उपस्थापितवान्। अन्यः अपि विचारः कृतः वर्तते। काशिकायाः या पदमञ्जरी टीका वर्तते या च न्यासटीका वर्तते, तस्यां पदमञ्जरी टीकायां न्यासटीकायां च एतस्मिन् विषये विचारः कृतः वर्तते यत् प्रपञ्चार्थं भविष्यति, स्वरूपपरत्वं भविष्यति, अर्थपरत्वं वा भविष्यति, अथ च भिन्नः इत्यत्र भिदधातुः तद्धात्वर्थक्रियानिरूपितकारकत्वमादाय पंचमी ध्रुवमपायपादानमित्तनेन सूत्रेण भविष्यति न वा। अयं विचारः पंचमी कारके एव एतदेव सूत्रव्याख्यान प्रसंगे गदाधरेण महतारम्भेण अयं विचारः कृतः। अतः इदानीमहं न व्युत्पत्तिवादं पाठयामि किन्तु सिद्धान्तकौमुदीं पाठयामि। अतः व्युत्पत्तिवादे यः विचारः कृतः वर्तते सः विचारः इदानीं मया त्यक्तः। यदा कदाचित् प्रसङ्गः आगमिष्यति तदा तं विचारम् अवश्यमेव करिष्यामि। भवतु इदानीम् अस्मिन् पटले ये आचार्याः सन्ति ये मां श्रुतवन्तः शृण्वन्ति च, तेषां समेषाम् आचार्याणाम् अहं हृदयेन कार्तज्ञं बिभर्मि, धन्यवादं वितरामि। अथ च अत्र पश्यामि अस्मिन् पटले अस्माकं मित्रं कुञ्जबिहारी द्विवेदी महाभागाः इदानीं वर्तन्ते। तेषां कृते इदमेव कथयामि यत् तेषाम् उत्तरोत्तरवृद्धिः स्यात्, सर्वदा तेषां यशः स्यात्, सर्वदा तेषां यशोवर्धनं स्यात् इत्येव उक्त्वा अहं विरमामि। नमामि च। अन्येपि बहवः आचार्याः अत्र विराजन्ते अस्मिन् पटले आत्मानं संयोजितवन्तः इदानीम् अहं पश्यामि, किन्तु समेषां नामना उच्चारणं कृत्वा नैव किञ्चित् कथयामि, किन्तु इदमेव कथयामि यत् भवन्तः सर्वे मां श्रुतवन्तः। एतेषां कृते पुनः पुनः अहं धन्यवादं वितीर्य नमामि, विरमामि च। अन्ते च भगवन्तं महाकालं प्रणम्य अथ च विश्वनाथं नमस्कृत्य विद्या अधिष्ठातृत्वेन विराजमानानां भगवतीं अन्नपूर्णां प्रणम्य तेषां चरणकुशेषयोः प्रणामाञ्जलिं समर्प्य विरमामि। धन्यवादाः।